नमस्कार मित्राणि, शुभसन्ध्या। तो सम्प्रति वयं कादम्बरीसम्पर्के चर्चां कुर्मः। अत्र प्रमुखत्वेन वयं मुख्यरूपेण पश्यामः कादम्बरी इत्यस्य रचनाकारः, पुनश्च तस्य जीवनवृत्तान्तं, पुनश्च कादम्बरी इति कथासाहित्यस्य सम्पूर्णं सारांशमपि अत्र चर्चां कुर्मः। तत्र के प्रमुखपात्राणि सन्ति, केषां भूमिका महत्त्वपूर्णं भवति इत्यादि विषये चर्चां कुर्मः। यत् सत्रं खलु अस्माकम् RST भवतु अथवा PGT भवतु, उभयत्रापि आवश्यकम् अत्यन्तं भवति एव। तर्हि आरम्भं कुर्मः। ततः पूर्वं ये केऽपि अत्र नूतनाः सन्ति, ते तु नियुक्तिसम्पर्के सूचनाः प्राप्तुं भवन्तः अत्र इन्स्टाग्राम् मध्ये फ़ालो कर्तुम् अर्हन्ति। पुनश्च PDF आदिकं प्राप्तुं भवन्तः टेलिग्राम् मध्ये प्रविशन्तु एव। आरम्भं कुर्मः। यदि पश्यामः चेत् तत्र प्रारम्भिकसमये तत्र कादम्बरी इत्यस्य रचनाकारः भवति बाणभट्टः इति। अतः ततः पूर्वं सामान्यरूपेण बाणभट्टस्य जीवनचरित्रं विषये चर्चां कुर्मः एव। कादम्बरी इति काव्यस्य रचनाकारः कः इत्युक्ते बाणभट्टः भवति। अग्रे पश्यन्तु, सः निवासी आसीत् शौणः इति नदी भवति, तस्य समीपे एव प्रीतिकुट इति एकं ग्रामं भवति, तत्रैव तस्य जन्मस्थानम् आसीत् एव, यत् इदानीम् अस्माकं बिहारप्रदेशे अस्ति एव। सः सम्राट् हर्षस्य एव किम् आसीत्, सभायाः सभापण्डितः अथवा राजपण्डितरूपेण एव आसीत् एव। कदाचित् प्रश्नः भवति एव, बाणभट्टः कस्य सभायाः सभापण्डितः आसीत् इत्युक्ते सम्राट् हर्षस्य एव सभायाः सः सभापण्डितः आसीत् एव। किञ्चित् एतत् स्मरणे स्थापयन्तु, हर्षः पुनश्च श्रीहर्षः द्वयं भिन्नं भवति। हर्षं नीत्वा एव हर्षचरितस्य रचनां भवति, पुनश्च श्रीहर्ष यः भवति सः भवति नैषधीयचरितस्य रचनां करोति। अतः एतद् द्वयं किञ्चित् भवन्तः केचन अपि कन्फ्यूस् भवन्ति, अतः एतत् किञ्चित् स्पष्टतां भवतु एव। बाणभट्टस्य पितामहं यदि पश्यामः चेत् बाणभट्टस्य पितामहः भवति अर्थपतिः इति, तस्य पिता भवति चित्रभानु इति। एतत् सर्वं कादम्बरी ग्रन्थे पुनश्च कादम्बरीकाव्ये पुनश्च हर्षचरिते अपि सः स्पष्टरूपेण उल्लेखं करोति बाणभट्टः एव। बाणभट्टं त्यजामः चेत् अन्यसंस्कृतकवीनां विषये सम्यक् रूपेण वयं तथ्यं प्राप्तुं न शक्नुमः। तस्य माता भवति राजदेवी इति, पत्नी तस्य भवति मयूरभट्टस्य भगिनी एव। मयूरभट्टः भवति सूर्यशतकस्य रचनाकारः भवति, स एव तस्य भवति किं मयूरभट्टः, तस्य भगिनी एव भवति बाणभट्टस्य पत्नी एव। तस्य पुत्रमेकम् अस्ति, पुत्रद्वयं तु वास्तविकरूपेण अस्ति, किन्तु तेषु भूषणभट्टः यः भवति, पुलिन अथवा पुलिन्दभट्टः इति नाम्नापि प्रसिद्धं भवति। सः कादम्बरी इत्यस्य उत्तरभागम् इत्युक्ते परवर्तिभागं रचनां करोति, अतः तस्य नाम एव प्रसिद्धं भवति। तस्य भगिनी एका आसीत् मालती इति, तस्य भ्राताद्वयम् इत्युक्ते एकः भवति चित्रसेनः, अपरः एकः मित्रसेनः। बाणः एतत् सर्वमपि कुत्र इत्युक्ते स्वपरिवारविषये कुत्र उल्लेखं करोति, स्वकीयं हर्षचरितस्य प्रथमत्रयम् उत्सवासेव एतत् सर्वम् उल्लेखं करोति। पुनश्च कादम्बरी इत्यस्य प्रस्तावनामध्ये अपि सः एतत् सर्वमपि उल्लेखं करोति एव, स्वकीयपरिवारस्य परिचयं तत्र उल्लिखति एव। पुनरेकवारं सर्वे नाम मुख्यबिन्दवः किञ्चित् स्मरणे स्थापयन्तु। सम्राट् हर्षस्य एव सभापण्डितः आसीत्, पितामहः आसीत् अर्थपतिः, पिता आसीत् चित्रभानु, माता आसीत् राजदेवी। पुनश्च मयूरभट्टः यः भवति सूर्यशतकस्य रचनाकारः, तस्य भगिनी एव तस्य पत्नी आसीत् बाणभट्टस्य। तस्य एकः पुत्रः एव भूषणभट्टः, यः कादम्बर्याः उत्तरार्धस्य एव रचनां करोति। एवं प्रकारेण तस्य संक्षिप्तजीवनपरिचयं भवति। इतोपि सामान्यरूपेण ज्ञातव्यमस्ति, तस्य वंशः आसीत् एव वात्स्यायनवंशस्य अथवा गोत्रस्य आसीत्। सः मुख्यरूपेण शैव उपासकः आसीत्। अहं दृष्टवान् कुत्रचित् एव एकत्र प्रश्नः आसीत्, बाणभट्टः कस्य उपासकः आसीत् इति। अतः सम्यक् विकल्पः भवति, शिवस्य उपासकः आसीत्। बाणस्य रीतिः आसीत् पाञ्चालीरीतिः तस्य आसीत्। बाणस्य जीवनम् अत्यन्तं कष्टदायकम् आसीत्। केवलं बाणः इति न, संस्कृतसाहित्यस्य ये केऽपि कवयः अधिकाधिकाः सन्ति, तेषां बाल्यजीवनं तथैव आसीत् एव। यथा बाल्यावस्थायामेव तस्य मातुः वियोगं भवति, पुनश्च 14 आयुः यदा तस्य भवति तस्मिन् समये तस्य पितुः अपि स्वर्गवासं भवति। अतः 14 वयसि एव तस्य मातुः एव दिवं गतः भवति। अग्रे सः बहु कष्टेन जीवति, स तु भिन्नप्रसङ्गः अस्ति एव। अग्रे किञ्चित् पश्यन्तु, कदाचित् प्रश्नः आगच्छति एव, बाणस्य समयः किम् आसीत्। बाणस्य समयः आसीत् 7मा शताब्दी इष्टपूर्व इति। ख्रीष्टाब्दे 7मा शताब्दी एव तस्य समयः आसीत्, 7मा शताब्दे पूर्वम्
इत्युक्ते ततः पूर्वं यतोहि तस्मिन् समये एव हर्षस्य किं तत्र शासनमासीत्, अतः तत् किं बाणस्य सम्यक् तस्मिन् समये आसीत् इति तस्य मतं भवति। बाणस्य विवाहः किं भवति, बाणस्य विवाहं पूर्वमेव उक्तवान् एव, मयूरभट्टः यस्य भवति सूर्यशतकस्य रचनाकारः, तस्य भगिन्या सह तस्य विवाहं भवति एव। बाणस्य प्रमुखत्वेन वयं तु जानीमः, तस्य कृतित्रयं प्रसिद्धं भवति। यत् खलु एका कथा भवति, यत् कादम्बरी इति उच्यते, तत् प्रसिद्धा कथा भवति। द्वितीयं भवति कादम्बरी अनन्तरम् आगच्छति आख्यायिका, हर्षस्य जीवनचरित्रं, हर्षस्य चरित्रं दृष्ट्वा एव तत् लिखति हर्षचरितम् इति। परवर्तिसमये एकं मुक्तककाव्यं लिखति यद् भवति चण्डीशतकम् इति। इत्युक्ते तत्र प्रसिद्धित्रयं भवति, कादम्बरी, हर्षचरितं, चण्डीशतकम् इति। चण्डीशतकं भवति मुक्तककाव्यमेव। परवर्तिसमये इतोपि तस्य कृतिद्वयं समाजे उपलभ्यते, यथा मुकुटताडितक इति यद् तस्य नाटकं भवति, अपरम् एकं पार्वतीपरिणय यद् नाटकं भवति। एवं प्रकारेण पञ्चकृतयः तस्य सन्ति। केषुचित् स्थानेषु त्रयः अथवा पञ्च पृच्छति चेत् तत्र भवन्तः निसन्देहेन एव त्रयः इति चेतुं शक्नुवन्ति। यतोहि प्रसिद्धिः, तत्र प्रश्नं द्रष्टव्यं, बाणभट्टस्य कति कृतयः सन्ति इत्युक्ते पञ्चचयनं कुर्वन्तु, प्रसिद्धाः कति सन्ति इत्युक्ते त्रयः इति चयनं कुर्वन्तु। अग्रे पश्यामः। तो इदानीं कादम्बरी विषये पश्यामः। कादम्बरी इत्यस्य रचनाकारः भवति बाणभट्टः। वास्तविकरूपेण कादम्बरी एका का भवति, कथा भवति। यथा सर्गानुगुणं भवति, महाकाव्यानि सर्गानुगुणं भवन्ति, खण्डकाव्यानि अपि तथैव भिन्नभिन्नरूपेण भवन्ति। तथैव एतदपि किं भवति, खण्डद्वयं भवति, एकं भवति पूर्वार्धः, अपरमेकं भवति उत्तरार्धः इति। पूर्वार्धस्य रचनाकारः स्वयमेव बाणभट्टः करोति, उत्तरार्धं सम्पूर्णं करोति तस्य पुत्रः भूषणभट्टः इति। परवर्ती अस्ति एव तत्र रसः, कादम्बरी मध्ये यदि वयं पश्यामः चेत् रसः भवति शृङ्गाररसस्य एव प्रयुक्तः अधिकाधिकः भवति। उपजीव्यं यदि काव्यं किमपि अस्ति चेत् उपजीव्यं काव्यं तस्य भवति गुढान्यस्य बृहत्कथातः एव गृहीतं भवति। यतः सामान्य टङ्कणदोषः अस्ति एव, तत् गुणाढ्य इति भवति वास्तविकरूपेण। तद् अस्माकं यः टैपिङ्ग् कणः अस्ति सः किञ्चित् अशुद्धं करोति एव। नायकः अत्र पश्यामः चेत् अत्र नायकः भवति चन्द्रपीडः, यस्य अपरपि एकं नाम शूद्रकः इति भवति। नायिका भवति कादम्बरी इति। सः नायकः वैशम्पायनः, पुनश्च सः नायिका महेश्वता भवति। एतत्तु सामान्यरूपेण पुनरेकवारं स्मारयामि। लेखकः भवति कादम्बरी इत्यस्य बाणभट्टः। कादम्बरी वास्तविकरूपेण एका भवति, कथा भवति। कादम्बर्याः भागद्वयं भवति, एकं भवति पूर्वार्धः, अपरमेकमस्ति उत्तरार्धः इति। कादम्बरी मध्ये रसः यदि किमस्ति चेत् तत्र रसः भवति शृङ्गाररसः इति। कुतः गृहीतं भवति, गूढाढ्यस्य बृहत्कथातः एव सङ्गृहीतं भवत्येव। नायिका अत्र भवति चन्द्रपीड, नायिका अस्ति कादम्बरी, सः नायिका भवति वैशम्पायनः, पुनश्च महाश्वेता इति। अत्र कादम्बरी किमर्थम् इत्युक्ते प्रसिद्धमस्ति इत्युक्ते अत्र वैशिष्ट्यं भवति, जन्मत्रयस्य कथा अत्र वर्णितं भवत्येव। इत्युक्ते यः चन्द्रपीडः अस्ति, यः अत्र नायकः चन्द्रपीडः अस्ति, तस्य पूर्वजन्म पुनश्च परवर्तिजन्म एतयोः विषयवर्णनं भवति। इत्युक्ते जन्मत्रयस्य कथा वर्णनं भवति। अतः एतत् तदनुगुणं जन्मत्रयस्य कथाम् आधारीकृत्य एव प्रसिद्धं प्राप्नोति एव। कादम्बर्याः उत्तरार्धे यद् अस्ति इत्युक्ते प्रथमखण्डं यद् अस्ति, पूर्वार्धे एतस्य रचनाकारः स्वयं बाणभट्टः भवति। किन्तु यत् उत्तरार्धः अस्ति तस्य सम्पूर्णं कः करोति, सम्पूर्णतां करोति तस्य पुत्रः भूषणभट्टः एव तत् सम्पूर्णतां प्राप्नोति। अतः तदर्थमपि एका कथा अपि प्रसिद्धं भवति। यदा बाणभट्टस्य मृत्युः भवति तस्मिन् समये सः उभयोः पुत्रम् आहूय पृच्छति, अग्रे एकं शुष्कं वृक्षं प्रदर्शयति, पृच्छति, वृक्षं दृष्ट्वा वाक्यं वदतु। ज्येष्ठपुत्रः यः अस्ति, ज्येष्ठपुत्रः सः वदति एव, अरे अग्रे एकः शुष्कवृक्षः अस्ति इति। किन्तु यः कनिष्ठपुत्रः अस्ति सः वदति, अरे शुष्ककाष्ठ विलसति अग्रे, एवं किं तस्य वाक्यम् आसीत्, अहं सम्यक् रूपेण न स्मरामि। शुष्ककाष्ठ विलसति अग्रे इति सः वदति। यद् परमेव बाणभट्टः किं करोति, तस्मै एव तस्य पुस्तकस्य रचना इति दायित्वं प्रयच्छति एव। प्रमुखपात्राणि इति पश्यामः चेत् चन्द्रपीडः, पुनश्च कादम्बरी, पुण्डरीकः, महाश्वेता, एतत् एकं गच्छति एव। पूर्वजन्म एव यथा शूद्रकः, तारापीड, विलासवती, सुकनास, मनोरमा, वैशम्पायन, पुनश्च इन्द्रपुथः इति भवति, इन्द्रायुथः यः खलु तस्य अश्वः भवति, पत्रलेखा यः तत्र दासी भवति, जाम्बाली भवति, चाण्डालकन्या भवति, शबर भवति, एते सर्वे तत्र किं भवन्ति, तत्र प्रमुखपात्राणि सन्ति एव। अग्रे पश्यामः एव
कादम्बरीमध्ये यदि अलङ्कारविषये पश्यामः चेत् तत्र श्लोकेषु के अलङ्काराः सन्ति इत्युक्ते विरोधाभास अलङ्कारः अस्ति, पुनश्च श्लेष अलङ्कारः अस्ति, इतोपि परिसङ्ख्या अस्ति, अनुप्रास अलङ्कारस्य प्रयोगः, उपमा अलङ्कारस्य, रूपक अलङ्कारस्य, उत्प्रेक्ष्य अलङ्कारस्य, एतेषां सर्वेषाम् अलङ्काराणामपि तत्र प्रयुक्तः भवति एव। कादम्बरी यदि तु प्रमुखवर्णनं तु ज्ञातवन्तः एव, शूद्रकस्य वर्णनम् अस्ति, शुकवर्णनम् अस्ति, चाण्डालकन्यावर्णनं भवति, विन्ध्याट्य विन्ध्याटविवर्णनं भवति, सवरसैन्यवर्णनं भवति, अग्रे पुनश्च सम्मलिवृक्षस्य वर्णनं भवति, जाम्बल्याश्रमविषये वर्णनं भवति, जावलिवर्णनं भवति, उज्जयिनीवर्णनं भवति, तारापीठस्य वर्णनं भवति, इन्द्रयूथस्य वर्णनं भवति, एवं बहुषु विषयेषु अत्र वर्णनं भवति एव। एतत् यत् जन्मत्रयस्य वृत्तान्तम् एकवारं पश्यन्तु। यः चन्द्रपीठ अस्ति तस्य एव किं भवति, पूर्वजन्म परवर्तिजन्म अस्ति। तस्य मुख्यजन्म किं तत्र प्रसिद्धं भवति, चन्द्रपीठ इति। तस्य पूर्वजन्म आसीत् चन्द्रमा इति, परवर्तिजन्म आसीत् शूद्रक। पुनश्च चन्द्रपीठस्य द्वितीयजन्मे नायिका भवति वैशम्पायन। क्षम्यतां, क्षणम् एकं। चन्द्रपीठ तत्र कः अस्ति, क्षम्यतां, तत्र सः नायकः एव भवति। सः भवति किं भवति, चन्द्रपीठस्य समये वैशम्पायनः भवति, चन्द्रमा समये पुण्डरीकः भवति एव, परवर्तिसमये शुकः भवति एव। पुनश्च पत्रलेखा या अस्ति सा रोहिणी भवति, पत्रलेखा भवति। एवं प्रकारेण तत्र किं भवति, सम्पूर्णं जन्मत्रयस्य वृत्तान्तं तत्र उल्लेखः भवति। एतत् किञ्चित् स्मरणे स्थापयन्तु। प्रथमपङ्क्तिद्वयम् इत्युक्ते चन्द्रपीठस्य पूर्वजन्म नाम आसीत् चन्द्रमा, परवर्तिजन्म नाम आसीत् शूद्रक इति। अग्रे पश्यन्तु, जन्मत्रयस्य वृत्तान्तम् अत्र वर्णनं भवति एव। कादम्बरी पूर्वार्ध उत्तरार्धे तत्तु मया उक्तमेव पूर्वमेव, तस्य पूर्वार्ध उत्तरार्ध इति भवति। कादम्बरी तत्र नायकः भवति। कादम्बरी इत्यत्र यः नायकः अस्ति चन्द्रपीठ, स वास्तविकरूपेण धीरुदत्तनायकः एव भवति एव। अग्रे इतोपि किञ्चित् पश्यामः। कादम्बरी यदस्ति तत् पाञ्चालीरीतिः एव तत्र बहुत्र दृश्यते एव। यथा तत्र उल्लेखः अपि अस्ति, शब्दार्थयोः समौगुम्फः पाञ्चालीरीतिरुच्यते। पाञ्चालीरीतिः कुत्र उच्यते, यत्र शब्द अर्थयोः मध्ये समगुम्फः भवति तस्मिन् स्थाने पाञ्चालीरीतिः उच्यते एव। बृहत्कथासरित्सागरस्य कदाचित् प्रश्नः भविष्यति। बृहत्कथा तु वयम् उक्तवन्तः एव। बृहत्कथया कुतः गृहीतम् अस्ति इत्युक्ते तत्र भवति बृहत्कथया 59 इत्युक्ते 59तमतरङ्गतः एव एतं वृत्तान्तमेव गृहीतं भवति एव। कादम्बरी शब्दस्य वास्तविकं शब्दं किमस्ति इति अपि प्रश्नः कदाचित् आगच्छति। कादम्बरी इति शब्दस्य वास्तविकम् अर्थं भवति मदिरा इत्युक्ते मद्यम् इति। एतत्तु जानीमः एव। कादम्बरी उत्तरभारतम् एव तत्र भूषणभट्ट एव रचनां करोति। कादम्बरी रसभरणे समस्ते एव मत्तो न किञ्चित् अपि चेततयो जनोऽयम्, एतदेव तत्र प्रसिद्धं वाक्यं भवति। अग्रे पुनश्च मङ्गलाचरणविषये अत्र वर्तते। कादम्बरी मङ्गलाचरणे त्रिगुणस्वरूप अजन्मा परं ब्रह्मस्य नमस्कारम् अत्र करोति एव। अग्रे इतोपि वदति, कादम्बर्या मङ्गलाचरणं कीदृशं मङ्गलाचरणम् इति नमस्कारात्मकमङ्गलाचरणमस्ति। कदाचित् प्रश्नः अपि आगच्छति, कादम्बर्या मङ्गलाचरणं कीदृशं मङ्गलाचरणम् इत्युक्ते नमस्कारात्मकमङ्गलाचरणं भवति। मङ्गलाचरणे छन्दं भवति, तत्र वंशस्थछन्दस्य एव प्रयुक्तं भवति। एतदपि किञ्चित् स्मरणे अस्माकं स्थापनीयं भवति। नमस्कार मङ्गलाचरणं तु त्रिविधम् एव अस्माकं ज्ञानम् अस्ति। यथा एकमस्ति एव नमस्कारात्मक, अग्रे पुनश्च आशीर्वादात्मक, अग्रे भवति वस्तुनिर्देशात्मक इति। एवं प्रकारेण तत्र मङ्गलाचरणं त्रिविधं भवति। तद् विषये तु यदि भवन्तः न जानन्ति तर्हि उपरि ऐ बटन् मध्ये तत्र वीडियो लिङ्क् अस्ति, तद् गत्वा भवन्तः द्रष्टुं शक्नुवन्ति मङ्गलाचरणसम्पर्के एव। अग्रे तत्र अग्रे वयं पूर्वमेव उक्तवन्तः एव, बाणभट्टशिवस्य भक्तः आसीत्। कादम्बर्या द्वितीयश्लोके भगवान् शिवस्य एव स्तुतिः तत्र भवति एव। चतुर्थश्लोके यदि वयं पश्यामः चेत् बाणः स्वकीय गुरुः एव यः भवति भक्षु अथवा भर्बु इति तस्य एव स्तुतिः करोति, वन्दनां करोति। अग्रे पुनश्च इतोपि अष्टमनवमश्लोके यदि वयं पश्यामः चेत् कादम्बरी कथया प्रशंसम् अत्र भवति एव। अग्रे पुनश्च सः कादम्बरी रचनासमये बाणः गुणाढ्यस्य बृहत्कथायाः तथा सुबन्धु वासवदत्तायाः प्रेरणां प्राप्नोति तस्मिन् विषये एव निर्दिशति एव। वास्तविकरूपेण यदि कादम्बरी स कुतः प्राप्नोति इत्युक्ते गुणाढ्यस्य बृहत्कथा पुनश्च सुबन्धु वासवदत्ता ततः स अभिप्रेरितं भवति इति ज्ञायते एव।
अग्रे अपि सः तदपि चिन्तयति यत् एतत् कथाद्वयं वास्तविकरूपेण गुणाढ्यस्य बृहत् कथा पुनश्च सुबन्धुः वासवदत्ता, एतयोः एतत् कथाद्वयतः एव सः अभिप्रेरितः भवति, किन्तु तयोः अपि कथयोः अपि सः किञ्चित् उत्तमां कथां रचयामि इति विधाय एव एतद् किं तद् कादम्बरी एव रचयति एव। अग्रे वदति कादम्बरीकथायाः आरम्भः शूद्रकः प्रभावः पुनश्च तस्य राजधानी विदिशा तत्र वैभवविषये वर्णनं भवति। परवर्तिसमये शूद्रकस्य दरबारं प्रति चाण्डालकन्या वैशम्पायन नामक शुकं नीत्वा एव आगच्छन्ति। कदाचित् प्रश्नः भवितुम् अर्हति शूद्रकस्य राज मञ्चं प्रति एव शुकं नीत्वा कः आगच्छति इत्युक्ते चाण्डालकन्या पुनश्च वैशम्पायन एव तत्र किं सुखं नीत्वा आगच्छन्ति एव। एतत्र अहम् उल्लेखं कृतवान् आसं, भवन्तः दृष्टवन्तः स्युः। अत्र आसीत् पश्यन्तु चाण्डालकन्या पुनश्च शूद्रक इत्युक्ते आरम्भः कुतः भवति भवन्तः द्रष्टुं शक्नुवन्ति। अत्र आरम्भः भवति वास्तविकरूपेण क्षणमेकं शूद्रकस्य तृतीयजन्मतः आरम्भः भवति। तस्मिन् समये किं भवति न चाण्डालकन्या पुनश्च वैशम्पायन नामकं शुकं नीत्वा इत्युक्ते वैशम्पायनस्य तृतीयजन्म यदि शुकम् आसीत् तं नीत्वा एव आगच्छति एव। अतः ततः एव कथायाः आरम्भः भवतिरेव। अग्रे अपि पश्यामः तस्य राजधानी कादम्बरीकथा आरम्भः राजधानी तत्र किम् अस्ति इत्युक्ते विदिशा इति तस्य राजधानी भवति, तदपि किञ्चित् स्मरणे स्थापनीयमेव। अग्रे भवन्तः अपि एतत् किम् अस्ति तत्र एकं प्रसिद्धं श्लोकम् अस्ति, राजा ह्यः प्रशंसाविषये अस्ति। इतोपि किञ्चित् यत्र केचन मुख्यबिन्दवः सन्ति, एतत्तु PDF भवन्तः प्राप्स्यन्ति एव। यत्र इतोपि केचन मुख्यबिन्दवः सन्ति, यथा भवन्तः गन्धर्वराजचित्ररथ पुनश्च मदिरायाः पुत्री भवति कादम्बरी, एतदपि किञ्चित् स्मरणे स्थापनीयं। कादम्बरी कस्य पुत्री आसीत् इत्युक्ते चित्ररथ पुनश्च मदिरा एतयोः पुत्री आसीत् इति अत्र स्पष्टं भवति। इतोपि पुण्डरीकमहर्षिः श्वेतकेतुः पुनश्च लक्ष्मीः पुत्रः आसीत्, एतदपि किञ्चित् स्मरणे स्थापनीयम्। इन्द्रायुधः अश्व सजीववर्णनं सजीवरूपेण एतावत् तस्य वर्णनं करोति, यदर्थं तद् बाणमेव तुरङ्गबाणनाम्नापि प्रसिद्धं भवति। एतं कादम्बर्याः सहचरी कः आसीत् इत्युक्ते कादम्बर्याः सहचरी आसीत् मदलेखा, एतदपि किञ्चित् स्मरणे स्थापनीयं भवति। एवं प्रकारेण केचन प्रमुखबिन्दवः ये बिन्दवः भवन्ति परीक्षार्थम् अत्यन्तमहत्त्वपूर्णं, तेषु विषयेषु एव अस्माकं चर्चा भवति। एतावत् एव भवति। चन्द्रपीडस्य राज्याभिषेकसमये तारापीडः मन्त्री सुकनास चन्द्रपीडमे उपदिशति, एतदपि किञ्चित् स्मरणे स्थापनीयं भवति। एतावत् एव केचन प्रमुखाः अंशाः सन्ति, यान् वयं सम्प्रति कादम्बरी पुनश्च बाणभट्टस्य जीवनसम्पर्के चर्चां कृतवन्तः। केचन इतोपि एकवारं पुनश्च बोधयामि, यथा बाणभट्टस्य प्रमुखः कृतित्रयं यथा कादम्बरी, हर्षचरितं पुनश्च अग्रे अस्ति एव चण्डीशतकम्, इतोपि एकं नाटकं पुनश्च एकं मुकुटताडिकं ताडितक पुनश्च पार्वतीपरिणय इति तस्य नाटकद्वयं भवति। तस्य जीवनसम्पर्के एकवारं पुनश्च सिंहावलोकनं कुर्वन्तु। हर्षस्य राजपण्डितः आसीत्, चित्रभानु तस्य पिता आसीत्, राजादेवी इति तस्य माता आसीत्, मयूरभट्टस्य भगिनी एव तस्य पत्नी आसीत्, पुनश्च तस्य पुत्रः भूषणभट्टः आसीत्। कादम्बरी भवति हर्षचरित्रे महाराज हर्षस्य एव विषये तत्र वर्णनं भवति। इतोपि कादम्बरी किं भवति जन्मत्रयस्य वृत्तान्तं नीत्वा कादम्बर्याः रचनां भवति एव। एवं कादम्बरी विषये तु वयं संक्षेपेण चर्चां कृतवन्तः। पुनः अग्रे इतोपि कांश्चन प्रश्नान् अपि सायङ्काले चर्चां कुर्मः। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः, शुभरात्रिः।